ओं नमो भगवते वासुदेवाय। लक्ष्मी वेंकटेश्वराय नमः। श्री गुरुभ्यो नमः। प्राची संध्या काचिदन्तर्निशाया प्रज्ञा दृष्टे रञ्जनश्रीरपूर्वा वक्त्री वेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तगुहकं सत्यं परं धीमहि। नूतन जलधर रुचये गोपवधूटी दुकूलचौराय तस्मै कृष्णाय नमः संसारमहीरुहस्य बीजाय नमः सभायै। जिज्ञासुभ्यः भक्तजनेभ्यः प्रणामाः। अद्य महान् आनंददायकः विषयः यत् रासपञ्चाध्याय्यां तावत् कामभक्त्या विरसितानां गोपिकानां कामभक्त्या मुक्तिः अधिगता इत्ययं विषयः सुनिपुणं भागवते दशमस्कन्धे रासपञ्चाध्याय्यां निरूप्यते। कृष्णस्तावत् साक्षात् परब्रह्मस्वरूपः। कर्षति भक्तानां दुःखजन्म प्रवृत्तिदोष मिथ्याज्ञानानीति कृष्णः अज्ञाननिवृत्तिं कृत्वा सुज्ञानप्रसादेन मोक्षप्रदाता भगवान् श्रीकृष्णः। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे इति भगवतः वचनानुरोधेनैव श्रीकृष्णपरमात्मा अवतीर्णः। तस्य भगवतः अवतारात् पूर्वमेव देवता स्त्रियः वर्तन्ते। ताः उद्धर्तुकामः मद आराधनार्थं तावत् ताः देवताङ्गनाः सम्भवन्तु भूमौ इति आदिष्टवान्। तदनुरोधेनैव गोपिकारूपेण देवतास्त्रियः अवतीर्णाश्च गोप्यः भगवतः महत्त्वश्रवणेन महत्त्वज्ञानेन भगवतः तासां लीलानाम् अनुभवेन च तस्मिन् अत्यन्तं प्रेमपूर्णाः सञ्जाताः। तत्र च तासां तावत् प्रथमतः कामभक्तिः एव आसीत्। तथापि ताः उद्धर्तुकाम एव आसीत् भगवान्। अत एव सः नूतन जलधर ऋक् जलधरः यथा जलं ददाति तथा भक्तानामपि अभीष्टं ददाति भगवान्। एवं गोपवधूटी दुकूलचोरः गोपवधूट्यः याः वर्तन्ते तासां दुकूलानि आच्छादकत्वात् मायारूपेण विद्यमानानि दुःखादीनि यानि वर्तन्ते तानि नाशयितुमेव तत्र भगवान् उद्युक्तः। ताश्च कन्याः कात्यायनी व्रतम् आचेरुः। कात्यायनी महामाये महायोगिन्यधीश्वरी नंदगोपसुतं देवी पतिं मे कुरुते नमः इति भगवन्तं कृष्णं पतिं मन्वानाः मासपर्यन्तं कात्यायनी महादेवीम् उद्दिश्य व्रतम् आचेरुः। एवं तासां व्रतादिकं दृष्ट्वा तासां भक्तिमपि ज्ञात्वा
भगवान् तत्र आगत्य हे साध्यः भवतीनां संकल्पः मया विदितः अतस्य भवदभीष्टमहम् अवश्यं दास्यामीति वक्तुकामः तत्र आगतः। परन्तु ताः यमुना नदीम् आगत्य तत्र स्नातुं तावत् स्वदुकूलानि निष्कास्य स्नानमाचेरुः। तत्समये भगवान् तासां दुकूलानि गृहीत्वा वृक्षम् आरुरोह। ताश्च स्नानानन्तरम् आगत्य अस्माकं दुकूलानि देहि इति प्रार्थितवत्यः। तथापि एवं नग्नाः सत्यः स्नातुं न शक्नुवन्ति भवत्यः, अयं च दोष एव भवति। अतश्च नमस्कारं कुरुता तदैव दुकूलानि अहं दास्यामि इत्यवदत्। परन्तु ताः अङ्गीकर्तुं न शक्ताः आसन्। तथापि यथा कथञ्चित् ताः हस्तद्वयमपि निष्कास्य भगवन्तं नमस्कृत्य भगवतः अनुग्रहं प्रापुः इत्यर्थः। अतश्च भगवान् तासां दुकूलानि दत्त्वा संकल्पः विदितः साध्यः न मयि आवेशितधियां कामः कामाय कल्पते भर्जिता क्वथिता धानाः प्रायो बीजाय नेष्यते इत्यवदत्। यथापि भवत्याः कामभक्त्या मयि आसक्ताः इति ज्ञायते एव, तथापि यो हि कामः मयि वर्तते स च कामः कामाय न कल्पते, सः कामो न भवति, अपि तु अत्यन्तं भक्तिरेव भवति इत्यर्थः। यथा भर्जिताः क्वथिताः अपि धानाः पुनः बीजाय नैव पारयन्ति इत्यर्थः। ताभिः धानाभिः यदा अंकुरादिकं नोत्पद्यते तथा भगवती संकल्पितः कामोऽपि तादृशः पुनः संसाराय न कल्पते इत्यर्थः। अतस्य ताः मुक्तिं दातुमेव भगवान् उद्युक्तः इत्यर्थः। अत एव किमवोचत् याताबलं व्रजं सिद्धाः मयेमादंस्यत क्षेपाः यमुद्दिश्य व्रतं चेरुः आर्यार्चनं सतीः इति ताः उद्दिश्य भवतां संकल्पः मया विदितः यमुद्दिश्य एता व्रतं चेरुः। अतस्य भवत्यः तत्र मम अभिप्रायानुरोधेन भवतीनाम् आनन्दं दास्यामेव। अतस्य क्षेपास तावत् मया सह गन्तुम् आगच्छता इत्यवदत्। अयमपि भगवान् परप्रेमरूपां भक्तिमेव तेषां दृष्ट्वा अनुगृहीतवान् इत्यर्थः। यमेष उन्निनीशते तमेष साधुकर्म कारयति इति सिद्धान्तः वर्तते। अतस्य ताः उद्धर्तु काम एवं चकार इत्यत्र न कोऽपि सन्देहः इत्यर्थः। अत एव मद्गुणश्रुतिमात्रेण मयि सर्वगुणाश्रये मनोगतिरविच्छिन्ना यथा गंगाम्भसः अम्बुधौ गंगाम्भः यथा अम्बुधौ मिलति तथा मद्गुणश्रुतिमात्रेणैव सर्वगुणाश्रये मयि येषां नो चेत् भक्तानां वा मनोगतिः अविच्छिन्ना भवति तेषां वा तासां वा अवश्यं मुक्तिः भवत्येव इति भगवतः संकल्पैव तादृशः भवति। अतस्य तास्तावत् अत्यन्तं भक्ताः इत्यत्र न कोऽपि सन्देहः। अतस्य भक्तिविषये तावत् पूजादिष्वनुरागः भक्तिः भवति इति कायिकभक्तिर्भवति इति पाराशर्यः वदति। एवं कथादिषु अनुरागः इति गर्गः भवति। ये कथादिकं शृण्वन्ति तास्तावत् वाचिकभक्त्या इव भगवन्तं प्राप्नुवन्ति इत्यर्थः। अत एव भगवानपि एवमेव मम कथादिषु येषां दृष्टिः वर्तते तेषां हृदि अहं स्थित्वा तेषां सकलाः आपदः अहं निष्कासयामि इति भगवतः प्रतिज्ञा वर्तते। नारदस्तावत् भक्तिस्वरूपम् एवं वदति। यथापि परमप्रेमस्वरूपा निर्गुणा भक्तिर्भवति एवं सगुणापि भक्तिरपि परमप्रेमरूपैव भवति। तत्र नारदः एवं वदति यत् तदर्पित अखिलाचारता तद्विस्मरणे परमव्याकृता। అంటే యత్ కర్మ అస్మాభిः క్రియతే తత్సర్వమపి భగవతే సమర్పణీయం భవతి। కిమర్థం భగవతే సమర్పణీయం భవతి ఇత్యుక్తౌ యది ఇంద్రియాణి తావత్ బహిరేవ గచ్చन्ति బాహ్య విషయేషు యది अस्माकं बुद्धिर्भवेत् चेत् तर्हि तत्र मनसः
सप्तसंशुद्धिर्न भवति इत्यर्थः। अतः यदि भगवती समर्पिते चेत् मनस्तावत् सप्तसम्पन्नं भवति। अतः च भगवदनुग्रहः अवश्यं प्राप्तुं शक्यते इति अभिप्रायेणैव नारदः महाभक्तिमान् तदर्पित अखिलाचारता समस्तानपि आचारान् भगवत्येव समर्पयेयुः इति वदति। तद्विस्मरणे यदि यत्किञ्चित् कार्यं क्रियते चेत् तर्हि तत्समये यदि भगवान् यदि न स्मर्यते चेत् भगवदर्पणं न क्रियते चेत् तदा परमव्याकुलता भवेत्। यासां वा परमव्याकुलता भवति। अस्माभिः भगवतः ध्यानं न कृतं खलु, भगवति समर्पणं न कृतं खलु इत्याकारक आवेदना तावत् येषां भवति त एव अत्यन्तं परमपवित्राः भक्ताः इति नारदः वदति इत्यर्थः। अत एव एतादृशभक्तिस्वरूपं तावत् तेषां वर्तते इति यत्र समाधानमपि नारदः वदति। अस्ति एवमेवं यथा व्रजगोपिकानां तद्विस्मरणे परमव्याकुलता एवं तदर्पित अखिलाचारता रूपा भक्तिस्तावत् व्रजगोपिकानां वर्तते इत्येव वदति। अयमेव विषयः अत्र रासपञ्चाध्याय्यां निरूप्यते इत्यर्थः। रासपञ्चाध्याय्यां तावत् रासो नाम रसेन प्रेम्णा बहु नर्तक नर्तकी प्रयुज्यः नृत्यविशेषः यो हि वर्तते सः रासः इत्युच्यते। तादृश रासविहारं तावत् भगवान् गोपिकाभ्यः अनुगृह्य तासां मुक्तिः यथा अदात् अयमेव विषयः अत्र निरूप्यते इत्यर्थः। अतश्च सर्वा अपि भगवतः वेणुनादं श्रुत्वा ताः स्त्रियः याः वर्तन्ते भक्ताः पतिभिः वार्यमाणाः अपि भगवतः सकाशम् आजग्मुः रात्रावेव। तमेव परमात्मानं जारबुद्ध्यापि संगताः जगुः गुणमयं देहं सद्यः प्रक्षीणबन्धनाः। यथापि कामभक्त्या साधारण भक्त्या वा मुक्तिर्भवति इति भद्रिकायाम् उच्यते इति भागवत व्याख्यानं वदति। अतश्च परमात्मानं जारबुद्ध्या संगताः तथापि गुणमयं देहं नाम सांसारिक देहं तावत् त्यजुः इत्यर्थः। बन्धनानि सर्वाणि निष्कासितानि भगवत्येव इत्यर्थः। अतश्च तदर्थमेव भगवतः सेवामेव कर्तुम् इव तत्र आगताः इत्यर्थः। तत्र अस्मिन् विषये महाराजः शङ्कां प्रस्तौति। कृष्णं विदुः परं कान्तं न तु ब्रह्मदया मुने गुणप्रवाहो परमः कथं गुणधियां कथम् इति वदति। साक्षात् भगवन्तं जारमेव ते अमन्यन्त। अतश्च सांसारिक विषये एव ताः आसक्ताः इति ज्ञायते। कथं वा तेषां निर्गुण परब्रह्म आनन्दस्वरूपं जायते इति तस्य महाराजस्य शङ्का। तस्य समाधानमपि शुक महर्षिः भगवान् वदति यत् कामं क्रोधं भयं स्नेहं ऐक्यं सौहृदमेव वा नित्यं हरौ विदधतः यान्ति तन्मयतां हिते इति वदन्ति। अतस्य अत्र विस्मयः न कार्यः इति तस्य अभिप्रायः। कामं वा भवतु क्रोधं वा भवतु भयं वा भवतु ऐक्यं प्रेम वा भवतु हरौ यदि समर्पिते चेत् तर्हि हरिस्तावत् महानुभावः परब्रह्मस्वरूपः। परब्रह्मणि येन रूपेण सेवा क्रियते तादृश तत्स्वरूपमेव तैः ज्ञायते। यस्य बलं वर्तते तस्य बलवतः एव स्वरूपं बलहीनस्य भवति इत्यर्थः संयोजने। अत्र भगवान् एतदपेक्षया बलवान् एव भवति भवतीनां भक्तानां तावत्। अतस्य कामस्य विद्यमानत्वेपि कामोऽपि निष्कामतामेव जगाम इत्यर्थः। अस्य अत्र शङ्का न कर्तव्या भवतः इत्येव एवं समाधानम् उक्तवान्। अत एव तत्रापि न माहात्म्यज्ञानविस्मृत्यपवादः। तस्य माहात्म्यम् अत्यन्तं वर्तते इत्याकारक ज्ञानं यद् वर्तते साक्षात् भगवानेव वा श्रीकृष्णपरमात्मा इति यत् ज्ञानं वर्तते तस्य विस्मृतिः कदापि तेषां न भवति। अतस्य व्यभिचारस्त्रीणां तावत् एतादृश जारस्य विषये तावत् इच्छा नास्त्येव। धनादि प्रयोजनमेव आवश्यकं भवति इत्यर्थः। अत्र तावत् एते भगवतः समागमेन भगवतः यत् स्वरूपं वर्तते भगवतः यत् ज्ञानं वर्तते ज्ञानानन्दमयत्वं
भगवतः याः लीलाः वर्तन्ते ताः भगवन्तं विना अन्यैः न कर्तुं शक्यन्ते इति तासाम् अभिप्रायः यो वर्तते सः सुदृढः एव आसीत् इत्यत्र न कोऽपि सन्देहः। अतश्च तद्विहीनं चेत् माहात्म्यज्ञानविस्मृतिः यदि भवेत् चेत् तर्हि जाराणां एव एतेषामपि भक्तिः नास्ति इति वक्तुं शक्यते एव, परन्तु तथा नास्त्येव। भगवान् महान् एव इत्येव तेषाम् अभिप्रायः। अतएव नास्त्येव तस्मिन् तत्सुखसुखित्वं जारस्त्रीणां तावत् व्यभिचारस्त्रीणां तावत् जारस्य सुखेनैव वयं सुखवत्यः भवेम इत्याकारक ज्ञानं तेषां नास्ति, तस्यापि ज्ञानम् आनन्दः भवति इत्याकारक विश्वासोऽपि तेषां नास्त्येव इत्यर्थः। एतास्तावत् तथा न भवन्ति, माहात्म्यज्ञानं सर्वदापि स्मरन्त्येव भगवतः, अतस्य ताः अत्यन्तं भक्ताः इत्येव तत्र अर्थः। अतएव कृष्णसौख्यमेव सौख्यम्। अतएव लोकवेदव्यापारन्यासोऽपि तैः कृतः, लौकिकव्यापारः तैः कृतोऽपि कृतप्राय एव, परन्तु विस्मर्यमाण एव। एवं वेदव्यापारोऽपि वेदविहितधर्मा वा लौकिकधर्मा वा ते धर्मा उपेक्षणीया इत्येव अभिप्रायः तासामासीत् इत्यर्थः। अतस्य साक्षात् परमात्मा भगवान् कृष्णस्तावत् सर्व अवतारस्वरूपः इत्येव तासां ज्ञानं वर्तते। ककारः कमलाकान्तः, ऋकारो राम इत्यपि, षकारः षड्गुणपतिः श्वेतद्वीपनिवासकृत्, नकारो नारसिंहाख्यः, अकारः अक्षरो अग्निभुक्, विसर्गसु तथा ज्ञेयौ नरनारायणावृषि इति गर्गभावते श्रीकृष्णपरमात्मनः सर्वावतारस्वरूपत्वं तत्र निरूप्यते। एतादृशज्ञानं तावत् एतासां गोपिकास्त्रीणाम् अस्त्येव इत्यत्र न कोऽपि संशीतिलेशावकाशः। अतएव भक्त्या वा कामभक्त्या वा मोक्षः नान्येन केनचित् भक्त्या अप्सरस्त्रीणाम् इति ग्रन्थादौ वर्तते। अतस्य भगवान् साक्षात् एवं प्रकारेण ताः उद्धर्तुमेव एवं कृतवान्, परन्तु सोऽपि साक्षात् धर्मोद्धरणाय तावत् भगवान् अवतीर्णः खलु। अतः एतादृश धर्मव्यतिक्रमः कथं कृतः इत्याकारकशङ्कायाः समाधानान्यपि अत्रैव भागवते दरीदृश्यन्ते। योगमायाम् उपाश्रित्य रन्तुं मनश्चक्रे इति, परदारा विनोदेन कन्दर्पजितत्व प्रसक्तिः नास्ति इति। योगमायाम् उपश्रितः इत्येव योगमाया प्रभावेण एवं कृतवान् इत्यपि वर्तते। आत्मा रामोऽप्यरीरमत् इति वर्तते। साक्षात् मन्मथः इति वर्तते। सुषैव आत्मनि अवरुद्ध सौरतः इति वर्तते। रासक्रीडा विडम्बनं यद् वर्तते कामविजयख्यापनाय एव। सर्वोऽपि मानवः एतादृश शृङ्गारादि रसानामेव प्रामुख्यं वर्तते इति न ज्ञातव्यं, परन्तु मोक्ष एव परमः पुरुषार्थः इत्येव ज्ञातव्यम् इत्याकारक अभिप्राय प्रकटनाय एव भगवान् एवं चकार इति ज्ञायते। अतश्च परदारा विनोदः भगवता कृतः इति न शङ्कनीयम्। यतोहि अयम् आत्मा रामः साक्षात् आनन्दस्वरूपः, धर्मधर्मि कल्पनया सकीयमेव आनन्दम् अनुभूय अत्यन्तम् आनन्दे एव सः वर्तते। अतस्य अन्येन सह आनन्दप्राप्तिः तस्य आवश्यक एव न भवति। अतस्य एतेषाम् आनन्ददानार्थमेव एवं प्रकारेण अरीरमत् रमयामास ताः स्त्रियः इत्यर्थः। अत एव शिशेव आत्मन्यवरुद्ध सौरतः नाम स्खलनादि दोषादिकं यद् वर्तते तत् भगवतः नास्ति इत्यर्थः। अतएव आत्मनि अवरुद्ध सौरतः रसरूपत्वेन यद् वीर्यादिकं वर्तते तद् अवरुद्धमेव तस्य भगवतः इत्यर्थः। अतस्य तत्र कन्दर्पजयी तावत् साक्षात् परमात्मा, अतस्य कन्दर्पजितत्वं तस्य नास्ति इत्यर्थः। अतएव भगवती येन प्रकारेणापि वा मनः यदि निवेश्यते चेत् तर्हि अवश्यं ते मुक्तिं प्राप्नुवन्ति इत्यत्रापि उदाहरणतया भागवते एवं दृश्यते। कामात् द्वेषात् भयात् स्नेहात् यथा भक्त्या ईश्वरे मनः आवेश्य तदघं हित्वा बहवः तद्गतिं गताः इत्येव उच्यते अत्र।
अत्र कामादेव आन्ध्रभाषायामपि कामोत्कण्ठितगोपिकल् इत्यादि पद्यानि अनेकानि पौत्रमहाभागस्य वर्तन्ते एव तत्र। अतश्च कामादेव गोपिकास्त्रियः मुक्तिं प्रापुः, द्वेषादेव शिशुपालादयः, कंसस्तावत् भयादेव। एवं प्रकारेण ते भक्ताः भगवति मनः निवेश्य मुक्तिं प्रापुः इत्यत्र न कोऽपि सन्देहः। अत एव गोप्यः कामात् भयात् कंसः, द्वेषात् चैद्यादयः नृपाः, सम्बन्धात् वृष्णयः, स्नेहात् यूयम्, यून्नाम पाण्डवाः इत्यत्र धर्मराजादयः, भक्त्या वयं नृपा इति नारदः उद्दिश्य एवं प्रकारेण वदति इत्यर्थः। तस्मात् केनापि उपायेन मनः कृष्णे निवेशयेत्। कामादियुक्तेन भक्तियोगेन प्रथमम्, अनन्तरं साधारणभक्त्या च अगम्यित्वा एवं प्रकारेण ते मुक्तिं प्रापुः इत्यर्थः। अत एव भगवानपि ताः उद्दिश्य न मयि आवेशितधियां कामः कामाय कल्पते, मयि आवेशितधियां कामः कामाय न कल्पते। यथा भर्जिता कथिता दानाः प्रायो बीजाय नेष्यते इति यदुच्यते तदेव इत्यर्थः। अत एव एतादृशभक्तिमतीनां साक्षात् गोपिकास्त्रीणां मुक्तिप्रदानाय तावत् वेणुनादश्रवणम् एकस्यां रात्रौ कृतवान्। तादृश वेणुनादश्रवणं आनन्दं प्राप्य गृहकृत्यानि हित्वा कामभक्त्या गोपीनां कृष्णमक्षम् आगमनं सञ्जातम् इत्यर्थः। अतश्च पितरः पतयश्च विचिन्वन्ति भर्तृशुश्रूषणं परो धर्मः भवतीनाम् एवं न गन्तव्यम् एवम् आगन्तव्यं न भवति भवति। अत्र अत्यन्तं घोरा इयञ्च आटवी भवति। अतश्च पुनः स्वस्वगृहानेव भवत्यः गच्छन्तु इति भगवान् तेषां बोधनं प्रस्तुवति परीक्षार्थमेव। अत एव किमुच्यते भवता श्रवणात् दर्शनात् ध्यानात् मयि भावः अनुकीर्तनात्। मयि भावः मयि भक्तिः कथं भवति इत्युक्तौ मम कीर्तनात्, मद्विषयकथा श्रवणात्, मम दर्शनात्, मम ध्यानादेव भवति। तत् न तथा सन्निकर्षेण सर्वदापि मम सन्निकर्षः अपेक्षितः इति नियमः नास्त्येव। सन्निकर्षः अनावश्यकः एव। मद्गुणादिकं श्रुत्वा मुक्तिं प्राप्तुं शक्नुवन्ति। अतश्च प्रतिजात ततो गृहान् एव पुनः गच्छन्तु इति अवदत्। तत्समये समाधानं तावत् एवं वर्तते, भर्तृशुश्रूषणं परः धर्मः इति भवता यदुच्यते तत् तावत् अस्माकं भर्ता सर्वेषामपि भर्ता भवानेव। यतोहि प्रेष्ठो भवान् तनुभृतान् किल बन्धुरात्मा, तनुभृतां सर्वेषामपि तमेव बन्धुः अस्माकं भर्तृस्वरूपेणापि भवानेव वर्तते खलु। अतस्य प्रतियानम् आवश्यकम्। एतावत्पर्यन्तं गृहेषु अस्माकं चित्तं सुखेन अवर्तत। अस्माकं कार्याणि तावत् अस्माभिः एवं क्रियन्ते स्म, तत् तया अपहृतमेव। अतस्य अधुना तावत् अस्माकं मनः अपहृत्य पुनः गच्छता इति वचनं तावत् न युक्तं भवता हे भगवन्। अतस्य अस्मासु विषये उपेक्षा न कर्तव्या इत्येव समाधानम् आसीत्। अत एव इति विकल्पितं तासां श्रुत्वा योगीश्वरेश्वरः प्रहस्य सदयं गोपीः आत्मारामोऽप्यरीरमत्। अत्यन्तं दयापूर्णः सन् गोपीः अनुगृह्य स्वयम् आत्मारामोऽपि आनन्दार्थं तावत् एतादृश आलिङ्गनादिकम् अनुभूय एवं प्रकारेण ताः आनन्दं जनयामास। तत्र एवं प्रकारेण भगवता आनन्दे अनुगृहीते सति ते अत्यन्तं गर्विताः सञ्जाताः। एवञ्च गर्विताः सत्यः आत्मानं स्त्रीणां मध्ये अधिकं मेनिरे। तां गर्वपरिहाराय तावत् अनुगृहीतुम् अन्तरधीयत भगवान्। अथ तास्य तदात्मानः चूतादीन् सम्बोध्य कृष्णस्थितिं पृष्ट्वा विरहबाधाम् अत्यन्तम् अनुभवन् किन्ते कृतं क्षिति तपः, हे क्षिति त्वया कीदृशं तपः कृतम् इति। तत्र चेतनाचेतन विवेकोऽपि एतादृश विरहजनानां न वर्तते इत्येव अर्थः। अतश्च एवं कृष्णलीलाः दैत्यवदादिकम् एवं सर्वमपि ते अभ्यनयन्। अतश्च अमी गोविन्दाङ्घ्रेणवः अत्यन्तं पवित्राः तान् रेणून् ब्रह्मादयः शिरसि ददुः। एवं तन्मनस्काः तदालापाः सञ्जाताः भगवन्तमेव एवं प्रकारेण
विचिन्वन्ति। अत एव ते विशिष्य एतावत् भगवतः चरित्रादिकं, भगवतः ज्ञानादिकं, भगवतः माहात्म्यादिकं एवं प्रकारेण गोपिकगीतरूपेण एवमेव प्रस्तुवन्ति। कथं जयतीधिकं जन्मना व्रज श्रयत इंदिरा तत्र यत्र तत्र हि दयित दृश्यतां त्वयि धृतासव त्वां विजन्वते। एवं प्रकारेण वयं भवतः दर्शनम् अपेक्ष्य भवन्तमेव अन्विष्यामः। भवान् तावत् एवं प्रकारेण गन्तुं न शक्नोति। न खलु गोपिका नन्दनो भवान् अखिल देहिनाम् अंतरात्मदृक् विघ्नसनार्चितः विश्वगुप्तये सख उदीयवान् सात्वताङ्कुले। अत्र भगवतः चरित्रं प्रस्तुवत्यः इमाः स्त्रियः एवं वदति, साक्षात् भवान् केवलं गोपिकानन्दनः न भवति, अपि तु अखिलदेहिनाम् अन्तरात्मते विद्यमानः प्रत्यगात्मस्वरूपः जगत्कर्ता तावत् साक्षात् भगवान् विघ्नसा अर्चितः। धर्मपरिरक्षणाय अधर्मवर्तिनां तावत् नाशाय तावत् ब्रह्मा तावत् प्रार्थितवान्। विघ्नसा अर्चितः सन् विश्वगुप्तये प्रपञ्चरक्षणाय तावत् हे सखे भवान् उदीयवान् सात्वताङ्कुले। सात्वताङ्कुले नाम सत्वन्तः सन् उपास्यत्तेन भगवान् वर्तते येषां ते सत्वन्तः। सत्वन्त एव सात्वन्तः। सात्वतामेव कुले साक्षात् परम पवित्र कुले भवता पवित्रम् एतत् कुलं यादवकुलं तादृशकुले भवान् सञ्जातः। तत्रापि विद्यमानाः अत्यन्तं भक्ताः एव भवन्ति। एतादृश पवित्र सात्वताङ्कुले सञ्जातः केवलं कर्म तावत् भवतः जन्मनः कारणं न भवति। साक्षात् जीवानामेव जन्मनः कर्म कारणं भवति। लीलयैव भगवान् साक्षात् जन्म गृहीतवान् इत्यर्थः। एतादृश परमात्मा इत्याकारक भावः कामभक्त्या विद्यमानानामपि एतासाम् एतादृशी आध्यात्मिक दृष्टिः आसीत् इत्ययं विषयः गोपिकागीतेन अत्यन्तं ज्ञायते एव। अतश्च ताः वदन्ति पतिसुतान्वयादीन् विहाय अत्र आगताः एतादृशः अस्मान् भवान् त्यक्तुं न शक्नोति इत्येव ते एवं प्रकारेण वदन्ति इत्यर्थः। एतादृश बाधां श्रुत्वा अत्यन्तं एते मया आसक्ताः इत्याकारक निश्चयेन भगवान् साक्षात् तत्र साक्षात् अभूव। अतश्च अनन्तरं च रासविहारं कर्तुं सम्प्रवृत्तः। अतश्च एवं परिष्वङ्गकराभिमर्श सिग्नेक्षणोद्दाम विलास हासैः रेमे रमेशः व्रजसुन्दरीभिः यथा अर्भकः स्वप्रतिबिम्ब विभ्रमः अनेक रूपधरो भूत्वा अनेक गोपिका स्त्रीणां मध्ये स्थित्वा बहुनर्तकी नर्तक प्रवृत्तः नृत्यविशेषः यो भवति तं नृत्यविशेषं तत्र कारयामास इत्यर्थः। कथम् इत्युक्तौ अनुकर्वन्नेव यथा अर्भकः स्वप्रतिबिम्बं जले दृष्ट्वा एव आनन्दम् आप्नोति तथैव स्वप्रतिबिम्बरूपेण स्वविग्रहान् अपि एवं प्रकारेण सृष्ट्वा ताभिः सह नार्याः मध्ये स्थित्वा भुजयोः तावत् तादृश हस्तौ निक्षिप्य एवं ताभिः सह अत्यन्तं रास नृत्यविशेषम् अत्र प्रस्तुतवान् इत्यर्थः। इमञ्च नृत्यविशेषं द्रष्टुं तावत् देवतापि तत्र आगताः कृत्वा तावन्तमात्मानं यावतीः गोपयोषितः यावत्यः गोपयोषितः वर्तन्ते तावन्तमात्मानम् अनेकरूपं कृत्वा रराम भगवान् ताभिः आत्मारामोऽपि लीलया इत्येव उच्यते इत्यर्थः। एवं प्रकारेण कामभक्त्या विद्यमानाः अपि ताः साक्षात् भगवतः ज्ञानमेव प्राप्य निर्गुण परब्रह्मस्वरूपत्वेनैव कृष्णं प्रापुः इत्यत्र न कोऽपि सन्देहः। तथापि उत्सवानन्तरं रासोत्सवानन्तरं गोप्यः एतावत्पर्यन्तं किमर्थं भवान् अदृष्टः वयं तावत् युष्मासु अत्यन्तं प्रेम्णैव विद्यमानाः तथापि मयि क्रोधः आगतो वा नो चेत् मयि प्रेमा नास्ति वा इति अभिप्रायं मनसि निधाय गाम्भीर्येण व्यङ्ग्यरूपेण प्रश्न समूहमेव प्रस्तुतवत्यः। श्रूयतां गोप्यः ऊचुः भजतोऽनुभजन्त्येते
एतद् विपर्ययं नोभयांश्च भजन्त्यन्ये एतन्नो ब्रूहि साधु भोः इति वदति। भजतः अनुभजन्ति ये उपकारं कुर्वन्ति पुनः तादृश्य प्रत्युपकारं कुर्वन्ति केचन जनाः लोके वर्तन्ते। एके एतद् विपर्ययं भजतोपि न भजन्ति, एके अभजतस्तु न भजन्त्येव। नोभयांश्च भजन्त्यन्ये, भजतः न भजन्ति अभजतोपि न भजन्ति, उपकारं कुर्वतः न भजन्ति उपकारम् अकुर्वतोपि न भजन्ति, भजतोपि केचन न भजन्ति। एतन्नो ब्रूहि साधुभोः किमर्थम् एवं प्रकारेण लोके वर्तते इति अस्मान् उद्दिश्य किमर्थं गतः वयं तावत् भवन्तं भजामः, भजतः अस्मान् उद्दिश्य किमर्थं गतम् इति अभिप्रायं मनसि निधाय एवं प्रकारेण पप्रच्छुः। श्रीभगवानुवाच समाधानं मिथो भजन्ति ये सख्यः स्वार्थ एकान्तोद्यमाहिते। लोके तावत् उपकारं कुर्वद्भ्यः प्रत्युपकारं ये कुर्वन्ति एवं प्रकारेण मिथः तत्र प्रत्युपकारकरणेन तेषां स्वार्थ एव तत्र सिद्ध्यति, स्वार्थार्थमेव ते उद्यताः इत्यत्र न कोऽपि सन्देहः। न तत्र सौहृदं धर्मः, तत्र प्रेम नास्ति, धर्मोऽपि नास्ति, स्वार्थार्थमेव तादृश एवं प्रकारेण वर्तन्ते इत्यतः परस्परसाहाय्यकारिणः। भजन्ति अभजतोऽपि ये वै, भजन्ति अभजतः ये उपकारं न कुर्वन्ति तथापि तेषां वा तासां वा परिस्थितिं दृष्ट्वा ये पुनः तेभ्यः ताभ्यो वा उपकारं कुर्वन्ति ते अत्यन्तं दयाशालिनः। यथा पितरः सन्तानादिकम् उपकारं करोतु मा करोतु, परन्तु ते तावत् पितरः यथा स्वसन्तानानि भजन्ति तथा दयाशालिनस्तावत् अभजतु भजन्त्येव। तत्र धर्मः निरपवादोऽत्र, तत्र कपटरहितः धर्मः तेषां वर्तते इत्यत्र न कोऽपि सन्देहः। सौहृदमपि तेषां वर्तते एव। भजतोऽपि न वै केचित् भजन्ति अभजतः कुतः। ये भजतः न भजन्ति तादृशः जनाः अभजतः भजन्ति इति अत्र विचार एव कर्तुं न शक्यते, न भजन्त्येव। आत्मारामाः ह्यपर्याप्तकामाः अकृतज्ञाः गुरुद्रोहः, ते आत्मारामाः स्वार्थैकजीवनाः अकृतज्ञाः एव गुरुद्रोहे भवन्ति, भरितोऽपि ये न भजन्ति तादृशानां विषये तावत् विचारः अस्माभिः न क्रियते एव। परन्तु अहं तावत् एतादृशः न भवामि इति वदति। कथं? नाहं तु सख्यः भजतोऽपि जन्तून् भजामि अमीषाम् अनुवृत्तये। ये मां भजन्ति तानहं न भजामि। किमर्थं न भजामि? तेषां मयि अत्यन्तम् अनुवृत्तिर्भवतु, मम विस्मरणं मा भूत्। भवत्यः गर्विताः सत्यः मां किञ्चिदेव विस्मृतवत्यः, अत एव भवतीनां तावत् मयि अत्यन्तं प्रेम भक्तिः भवेदिति अभिप्रायेण भवतीनां तावत् मयि अनुवृत्तिरेव सर्वदा भवतु इति अभिप्रायेण परोक्षं भजता इव मया तत्र एवं प्रकारेण तिरोहितं। यथा धनः अधनः लब्धधने विनष्टे, अधनस्य यदि धनं लब्धं स्यात् तादृशं धनं यदि विनष्टं भवति चेत् तर्हि तादृशधने एव चिन्ता तस्य भवति, तच्चित् अन्यत् निवृत्तः नैव जानाति। अत एव धनस्वरूपेण विद्यमानं मां प्राप्यापि गर्वितः सत्यः मां विस्मृतवत्यः, अतश्च मयि अनुवृत्तिः यथा भवेत् तथा कर्तव्यम् इति अभिप्रायेण परोक्षं विद्यमानेन मया उपकारे एव कृतः भवतीनाम् इति वदति। अतश्च एवं मदर्थ उज्झित लोकवेदस्वानां भवत्यः कीदृशाः मदर्थमेव लौकिकव्यापारं वेदविहितधर्मादिकं स्वकीय बन्धुजनमपि विहाय मय्येव अत्यन्तम् अनुवृत्तिं प्राप्य भक्ताः सञ्जाताः। अतश्च परोक्षं भजता मया तिरोहितम्, अत एव मयि असूया न कर्तव्या भवतीभिः इति वदति। एवमेव न पारयेऽहं निरवद्य संयुजाम्। एवं प्रकारेण मयि अत्यन्तं भक्तिमतीनां भवतीनां तावत् यत् कृत्यं वर्तते तस्य प्रत्युपकारः मया कर्तुं न शक्यते, यतोहि तद् अत्यन्तम् अनिर्वचनीयमेव कृत्यं। तादृशकृत्यमेव भवतीनां
तारणार्थम् उपयुक्तं भवतु इत्येव प्रत्यय विशिष्य मयि कर्तव्यं किमपि नास्त्येव भवतीनां प्रयत्नेनैव भवत्यः मुक्तिं प्राप्ताः इत्येव भगवान् तान् अनुगृहीतवान्। यामाभजन् दुर्जरगेहशृङ्खलाः अगुरुष्य दुर्जरगेहशृङ्खलाः सर्वापि निष्कासितावत् एवं प्रकारेण याः अत्र आगताः अतस्य भवतीनां कृत्यमेव भवतीनां मोक्षप्रदायकं भवति इति एवं प्रकारेण रासपञ्चाध्याय्यां तावत् भगवान् सखेयस्य माहात्म्यस्य एवं कामभक्त्या विद्यमाना अपि भगवद् यदि भक्तिर्भवेत् चेत् तर्हि तासामपि मुक्तिर्भवति इति उक्त्वा केवलं कामेनैव न हि कामात् क्रोधात् भयात् द्वेषात् केनापि कारणेन वा भवतु महात्मनि परमात्मनि यदि अविच्छिन्नतया मनः लग्नं क्रियते चेत् अवश्यं मुक्तिः भवति इत्येवं विषयः अत्र भागवते तावत् निरूपितः धर्मः धर्मः प्रोज्झितकैतगोत्र परमः निर्मत्सराणां सतं मात्सर्यरहिताः ये विद्यन्ते तेषां भक्तानां तावत् अत्र कपटरहितः धर्मः फलाभिसन्धिरहितः धर्मः यत्किञ्चिदपि फलं तत्र भक्तैः नापेक्षते। किमर्थमपेक्षणीयं यदि भक्तिः भवति वर्तेते चेत् तर्हि अस्माकम् आवश्यकानि सर्वाण्यपि प्रयोजनानि भगवान् एव साधयति इत्यर्थः। अत एव शृण्वतां स कथा कृष्णः एवं प्रकारेण अवश्यं तेषां हृदि स्थित्वा तेषां कष्टान् सर्वाणि निष्कासयति इत्येवं विषयः सर्वत्रापि भगवते तत्र निरूप्यते। विशिष्य कामभक्तिः अपि धर्मार्थकामोक्षाः ये पुरुषार्थाः वर्तन्ते कामस्य कामतृप्तिरेव फलं न भवति। जीवेत यावता जीवनपर्याप्त एव कामः तत्र अपेक्षणीयो भवति। तादृश जीवनपर्याप्तकाममेव तत्र मनसि निधाय मनसि तावत् साक्षात् सर्वकर्मार्पणं भगवते यदि क्रियते चेत् तर्हि जन्मराहित्यरूपः मोक्षः अज्ञाननिवृत्तिपूर्वकं दोषनाशपूर्वकं दोषेण कर्मनाशपूर्वकं कर्मनाशात् जन्मनाशपूर्वकं जन्मनाशात् दुःखनाशपूर्वकम् अवश्यं भक्तानां तावत् मुक्तिः भवति इत्येव अयं विषयः। भक्त्यापि मोक्षो भवति इत्येवं विषयः अत्र निरूप्यमानः अस्ति इति वर्तते। अत एव ते भगवतः लीलाः एवं प्रकारेण गायन्ति। श्रीनिलयं सखि श्रीनिलयं श्रीनिलयं सखि श्रीनिलयं धीमहि गोपीमानसहृदयं श्रीनिलयं सखि श्रीनिलयम् इति एवं प्रकारेण गोपिकाः भगवतः गीतान्यपि गायन्त्यः सख्यः मुक्तिं प्रापुः इत्येवं विषयः मया यथामति उक्तः। एवं प्रकारेण गोपिकांगनानां परमपवित्रां भक्तिं ज्ञात्वा अनुगृहीतवान् भगवान् इति प्रतिपादितं विषयं श्रुत्वा परीक्षित महाराजः पुनः शङ्कां प्रस्तौति। तथा हि संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवान् अंशेन जगदीश्वरः साक्षात् भगवान् धर्म संरक्षणार्थमेव आगतः अधर्मनाशाय च एवं प्रकारेण अवतीर्णः भगवान् धर्मसेतूनां वक्ता धर्मसेतूनां कर्ता विरुद्धम् एवं प्रकारेण शृङ्गारादि कार्यक्रमम् अनुसृतवान्। परदाराभिमर्शनं तावत् दोषाय एव भवति खलु। आप्तकामः यदुपतिः जुगुप्समेव कर्म कृतवान्। एतद्विषये केन अभिप्रायेण एवं कृतवान् इत्याकारिका शङ्का मम वर्तते। तादृशं संशयं छिन्दी हे महाभागा इति शुकं पृच्छति परीक्षित महाराजः। तस्य समाधानम् एवं प्रकारेण शुकमहर्षिणा प्रस्तूयते। दृश्यताम् धर्मव्यतिक्रमो दृष्टः ईश्वराणां च साहसं तेजीयसां न दोषाय
वह्ने सर्वभुजो यथा। अत्र हे महाराज, भवता प्रस्तूयमानः शङ्काविशेषः समीचीनः न भवति। एतावत्पर्यन्तं तस्य महानुभावस्य माहात्म्यं भक्तिमतां गोपिकाङ्गनानामपि भक्तिविशेषः सम्यक् प्रतिपादितः श्रुतः, तथापि भवतः शङ्का निरस्ता न भवति इत्युक्तौ अत्र एवं समाधानं प्रस्तूयते श्रूयताम्। साक्षात् ये च ईश्वराः महान्तः वर्तन्ते तेषां धर्मव्यतिक्रमः तत्र दृश्यते। अतश्च ये महानुभावाः ईश्वराः वर्तन्ते तेषां धर्मव्यतिक्रमम् अधर्माचरणं दृष्ट्वा साधारणः मानवः तादृशमेव अधर्मं नैव आचरेत्। तेषां दोषाय न भवति धर्मव्यतिक्रमः, तेषां तेजः तादृशं भवति। सर्वभुक् बह्निः अपवित्रं पवित्रमपि वस्तु यथा दहति तथापि तस्य दोषः यथा न भवति, तथा बह्निसदृशानां महानुभावानां विषये एतादृश्याः शङ्कायाः अवकाशः नास्ति। अत एव नैतद् समाचरे जातु मनसापि अनीश्वरः। यो हि अनीश्वरः अशक्तः साधारणः मानवः वर्तते तादृश धर्मव्यतिक्रमं महानुभावानां दृष्ट्वा मनसापि एवमेव अस्माभिः आचरणीयम् इत्याकारकः भावः नैव भवेदित्यर्थः। यदि अधर्मम् आचरेत् तर्हि अवश्यं सः विनश्यत्येव। मौढ्या तथा नैव आचरितव्यम्। यथा रुद्रः अब्धिजं विषं भुक्तवान् तथापि तस्य न कापि बाधा सञ्जाता, तेन विषभक्षणं कृतम् इत्यभिप्रायेण साधारणजनैरपि विषं यदि भक्ष्यते चेत् तर्हि तस्य हानिरेव भवेत् इत्यर्थः। अतश्च ईश्वराः यत् वक्तव्यं यत् कर्तव्यम् इति वदन्ति तदेव सत्यं भवति। तेषां यत् आचरितं वर्तते, अस्माभिः आचरितुं यत् शक्यं वर्तते तदेव आचरणीयं। यद् आचरितुं न शक्यते तादृश अधर्मरूपम् आचरणं तावत् अस्माभिः न प्रस्तोतव्यं। तेषां यत् वचः युक्तं बुद्धिमान् तदाचरेत्। वचसा एवं कर्तव्यम् इति तैः यदुच्यते तदेव अस्माभिः कर्तव्यम् अभिप्रायः। अतश्च कुशला आचरितेन येषां यथार्थो न विद्यते विपर्ययेण च अनर्थः। कुशलेन आचरणेन तेषां यत्किञ्चित् प्रयोजनं नास्ति, एवं विपर्ययेणापि अनर्थः तेषां निरहङ्कारिणां नास्ति। अतश्च साधारणजनाः महानुभावानां धर्मव्यतिक्रमं दृष्ट्वा अधर्माचरणं न कर्तव्यम्। तैः यद् अस्माभिः आचरितुं शक्यते तदेव आचरणीयम्। यद् तैः उच्यते कर्तव्यमिति तदेव अस्माभिः आचरणीयम् इत्यभिप्रायः। अतश्च महानुभावस्य श्रीकृष्णपरमात्मनः आनन्दस्वरूपस्य आत्मारामस्य या हि लीला वर्तते तादृशीं लीलाम् अनुसृत्य सर्वोऽपि साधारणजनः एवमेव धर्मव्यतिक्रमं नाचरेत् इति समाधानम् उक्तवान् श्रीशुकमहानुभावः। अत एव कामभक्त्या मुक्तिं गताः इत्यत्र न सन्देहः इत्यभिप्रायः। एतादृश अवकाशं दत्तवद्भ्यः संस्कृतपरिषत् महोदयेभ्यः, नीलकण्ठशर्ममहोदयेभ्यः, सुब्रह्मण्य सप्रभृति एते महाभागाः ये च वर्तन्ते तेपि अत्यन्तं संस्कृतभाषायाम् अनुरक्ताः सन्तः सेवनार्थं तावत् एतादृशकार्यक्रमान् निर्वहन्ति। अतश्च तेभ्यः कार्तज्ञं निवेद्य अहं विरमामि।